ॐ शन्नो मित्रः शं वरुणः ॐ शन्नो मित्रः शं वरुणः ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्नो भवत्वर्यमा शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्न इन्द्रो बृहस्पतिः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो विष्णुरुक्रमः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमो ब्रह्मणे नमो ब्रह्मणे नमस्ते वायो नमस्ते वायो नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि ऋतं वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि सत्यं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु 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 तद्वक्तारमवतु तद्भक्तारमवतु तद्भक्तारमवतु अवतु माम् अवतु माम् अवतु माम् अवतु वक्तारम् अवतु भक्तारम् अवतु भक्तारम् ॐ शान्तिः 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 ॐ शान्तिः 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 शीक्षां व्याख्यास्यामः शीर्षाव्या आख्यास्यामः शीर्षाव्या आख्यास्यामः वर्णस्वरः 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 मात्राबलम् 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 सामसन्तानः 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 इत्युक्तशीक्षाध्यायः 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 सह नौ यशः सह नौ यशः सह नौ यशः सह नौ ब्रह्मवर्चसम् सह नौ ब्रह्मवर्चसम् सह नौ ब्रह्मवर्चसम् अथातः सगुंहिताय उपनिषदां व्याख्यास्यामः अथातः सगुंहिताय उपनिषदौ व्याख्यास्यामः अथातः सगुंहिताय उपनिषदौ व्याख्यास्यामः पञ्चस्वधिकरणेषु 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 अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम्
अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासगुंहिता इत्याचक्षते तामहासगुंहिता इत्याचक्षते तामहासगुंहिता इत्याचक्षते अथाधिलोकम् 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 पृथिवीपूर्वरूपम् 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 द्यौरुत्तररूपम् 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 आकाशः सन्धिः आकाशः सन्धिः आकाशः सन्धिः वायुः सन्धानम् वायुः सन्धानम् वायुः सन्धानम् इत्यधिलोकम् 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 अथाधिज्योतिषम् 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 अग्निः पूर्वरूपम् अग्निः पूर्वरूपम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आदित्य उत्तररूपम् आदित्य उत्तररूपम् आपः सन्धिः आपः सन्धिः आपः सन्धिः वैद्युतः सन्धानम् वैद्युतः सन्धानम् वैद्युतः सन्धानम् इत्यधिज्योतिषम् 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 अथाधिविद्यम् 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 आचार्यः पूर्वरूपम् आचार्यः पूर्वरूपम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् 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 विद्यासन्धिः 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 प्रवचनगुं सन्धानम् प्रवचनगुं सन्धानम् प्रवचनगुं सन्धानम् इत्यधिविद्यम् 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 अथाधिप्रजम् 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 माता पूर्वरूपम् माता पूर्वरूपम् माता पूर्वरूपम् पितोत्तररूपम् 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 प्रजासन्धिः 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 प्रजननगुं सन्धानम् प्रजननगुं सन्धानम् प्रजननगुं सन्धानम् इत्यधिप्रजम् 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 अथाध्यात्मम् अथाध्यात्मम्
जिह्वासन्धानम् जिह्वासन्धानम् इत्यध्यात्मम् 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 इति मामहासगुंहिताः इति मामहासगुंहिताः इति मामहासगुंहिताः य एवमेतामहासगुंहिता व्याख्याता वेद य एवमेतामहासगुंहिता व्याख्याता वेद य एवमेतामहासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः सन्धीयते प्रजया पशुभिः सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा वृषभो विश्वरूपः यश्छन्दसा वृषभो विश्वरूपः यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव छन्दोभ्योऽध्यमृतात् सम्बभूव छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु समेन्द्रो मेधया स्पृणोतु समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् अमृतस्य देवधारणो भूयासम् अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् शरीरं मे विचर्षणम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा जिह्वा मे मधुमत्तमा जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् कर्णाभ्यां भूरिविश्रुवम् कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः ब्रह्मण कोशोऽसि मेधया पिहितः ब्रह्मण कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय श्रुतं मे गोपाय श्रुतं मे गोपाय आवहन्ति वितन्वाना आवहन्ति वितन्वाना आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः कुर्वाणा चिरमात्मनः कुर्वाणा
श्रियमावह ततो मे श्रियमावह ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा यशो जने सानि स्वाहा यशो जने सानि स्वाहा श्रेयान् वस्य सोऽसानि स्वाहा श्रेयान् वस्य सोऽसानि स्वाहा श्रेयान् वस्य सोऽसानि स्वाहा तन्त्वा भग प्रविशानि स्वाहा तन्वा भग प्रविशानि स्वाहा तन्वा भग प्रविशानि स्वाहा समा भग प्रविश स्वाहा समा भग प्रविश स्वाहा समा भग प्रविश स्वाहा तस्मिन् सहस्रशाखे तस्मिन् सहस्रशाखे तस्मिन् सहस्रशाखे निभगाहन्त्वयि मृजे स्वाहा निभगाहन्त्वयि मृजे स्वाहा निभगाहन्त्वयि मृजे स्वाहा यथा पः प्रवतायन्ति यथा वः प्रवदायन्ति यथा वः प्रवदायन्ति यथा मासा अहर्जरम् यथा मासा अहर्जरम् यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः एवं मां ब्रह्मचारिणः एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा धातरायन्तु सर्वतः स्वाहा धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवः सुवरिति वा एतात् तिस्रो
इत्या हृदयः भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृदयः भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृदयः तासामुहस्मैतान् चतुर्थीम् तासामुहस्मैतान् चतुर्थीम् तासामुहस्मैतान् चतुर्थीम् माहाचमस्यः प्रवेदयते माहाचमस्य प्रवेदयते माहाचमस्य प्रवेदयते मह इति मह इति मह इति तद्ब्रह्म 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 स आत्मा स आत्मा स आत्मा अङ्गान्यन्या देवता आह अङ्गान्यन्या देवताः अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भूरिति वा अयं लोकः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः सुवरित्यसौ लोकः सुवरित्यसौ लोकः मह इत्यादित्यः मह इत्यादित्यः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते आदित्येन वाव सर्वे लोका महीयन्ते आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भूरिति वा अग्निः भूरिति वा अग्निः भुव इति वायुः भुव इति वायुः भुव इति वायुः सुवरित्यादित्यः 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 मह इति चन्द्रमा आह मह इति चन्द्रमा आह मह इति चन्द्रमा आह चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वा ऋचः भूरिति वा ऋचः भूरिति वा ऋचः भुव इति सामानि भुव इति सामानि भुव इति सामानि सुवरिति यजोगुंषि सुवरिति यजोगुंषि सुवरिति यजोगुंषि मह इति ब्रह्म मह इति ब्रह्म मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते ब्रह्मणा वाव सर्वे वेदा महीयन्ते ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भूरिति वै प्राणः भूरिति वै प्राणः भुव इत्यपानः भुव इत्यपानः भुव इत्यपानः
इत्यन्नम् मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते अन्नेन वाव सर्वे प्राणामहीयन्ते अन्नेन वाव सर्वे प्राणामहीयन्ते तावा एताश्चतस्रश्चतुर्धा तावा एताश्चतस्रश्चतुर्धा तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः चतस्रश्चतस्रो व्याहृतयः चतस्रश्चतस्रो व्याहृतयः तायो वेद तायो वेद तायो वेद स वेद ब्रह्म स वेद ब्रह्म स वेद ब्रह्म सर्वे एस्मै देवा बलिमावहन्ति सर्वे एस्मै देवा बलिमावहन्ति सर्वे एस्मै देवा बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः स य एषोऽन्तर्हृदय आकाशः स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषोपनोमयः तस्मिन्नयं पुरुषो मनोमयः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अमृतो हिरण्मयः अमृतो हिरण्मयः अन्तरेण तालुके अन्तरेण तालुके अन्तरेण तालुके य एष स्तन इवावलम्बते य एष स्तन इवावलम्बते य एष स्तन इवावलम्बते सेन्द्रयोनिः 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 यत्रासौ केशान्तो विवर्तते यत्रासौ केशान्तो विवर्तते यत्रासौ केशान्तो विवर्तते यमोह्य शीर्षकपाले व्यपोह्य शीर्षकपाले व्यपोह्य शीर्षकपाले भोरित्यग्नौ प्रतितिष्ठति भूरित्यग्नौ प्रतितिष्ठति भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ भुव इति वायौ भुव इति वायौ सुवरित्यादित्ये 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 मह इति ब्रह्मणि मह इति ब्रह्मणि मह इति ब्रह्मणि आप्नोति स्वारा आज्यम् आप्नोति स्वाराज्यम् आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः वाक्पतिश्चक्षुष्पतिः
ततो भवति एतत्ततो भवति एतत्ततो भवति आकाशशरीरं ब्रह्म आकाशशरीरं ब्रह्म आकाशशरीरं ब्रह्म सत्यात्म प्राणारामं मन आनन्दम् सत्यात्म प्राणारामं मन आनन्दम् सत्यात्म प्राणारामं मन आनन्दम् शान्ति समृद्धममृतम् शान्ति समृद्धममृतम् शान्ति समृद्धममृतम् इति प्राचीनयोग्योपास्व इति प्राचीनयोग्योपास्व इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षन्द्योर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् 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 अथाध्यात्मम् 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 प्राणो व्यानोपान उदानः समानः प्राणो व्यानोपान उदानः समानः प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् चक्षुश्रोत्रं मनोवाक्त्वक् चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागुंसगस्नावास्थिमज्जा चर्मभागुंसगस्नावास्थिमज्जा चर्मभागुंसगस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् एतदधिविधाय ऋषिरवोचत् एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तं वा इदगुं सर्वम् पान्ते नैव पान्तग्स्पृणोतीति पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्म ओमिति ब्रह्म ओमिति ब्रह्म ओमितीदगुं सर्वम् ओमितीदगुं सर्वम् ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति
ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमिति ब्रह्मा प्रसौति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति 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 ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति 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 ऋतं च स्वाध्याय प्रवचने च ऋतं च स्वाध्याय प्रवचने च ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च आग्नयश्च स्वाध्याय प्रवचने च आग्नयश्च स्वाध्याय प्रवचने च आग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च
स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः सत्यमिति सत्यवचाराधीतरः सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः तप इति तपो नित्यः पौरुषिष्टिः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः तद्धि तपस्तद्धि तपः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव अहं वृक्षस्य रेरिव अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव कीर्तिः पृष्ठं गिरेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसम् द्रविणगुं सवर्चसम् द्रविणगुं सवर्चसम् सुमेधा अमृतोक्षितः सुमेधा अमृतोक्षितः सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोच्याचार्योऽन्ते वासिनमनुषास्ति वेदमनोच्याचार्योऽन्ते वासिनमनुषास्ति वेदमनोच्याचार्योऽन्ते वासिनमनुषास्ति सत्यं वद सत्यं वद सत्यं वद धर्मं चर धर्मं चर धर्मं चर स्वाध्याय आन्मा प्रमदः स्वाध्याय आन्मा प्रमदः स्वाध्याय आन्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मां व्यवच्छेत्सीः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मां व्यवच्छेत्सीः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मां व्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् सत्यान्न
प्रमदितव्यम् सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् भूत्यैन प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव मातृदेवो भव मातृदेवो भव पितृदेवो भव पितृदेवो भव पितृदेवो भव आचार्यदेवो भव आचार्यदेवो भव आचार्यदेवो भव अतिथिदेवो भव अतिथिदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि यान्यनवद्यानि कर्माणि यान्यनवद्यानि कर्माणि तानि सेवितव्यानि तानि सेवितव्यानि तानि सेवितव्यानि नो इतराणि नो इतराणि नो इतराणि यान्यस्माकगुं सुचरितानि यान्यस्माकगुं सुचरितानि यान्यस्माकगुं सुचरितानि तानि त्वयोपास्यानि तानि त्वयोपास्यानि तानि त्वयोपास्यानि नो इतराणि नो इतराणि नो इतराणि ये के चास्मच्छ्रेया गुंसो ब्राह्मणाः ये के चास्मच्छ्रेया गुंसो ब्राह्मणाः ये के चास्मच्छ्रेया गुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् श्रद्धया देयम् श्रद्धया देयम् अश्रद्धया देयम् अश्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् श्रिया देयम् श्रिया देयम् ह्रिया देयम् ह्रिया देयम् ह्रिया देयम् धिया देयम् धिया देयम् धिया देयम् संविदा देयम् संविदा देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात्
ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणाः सम्मर्षिणः ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः युक्ता आयुक्ताः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः अलोक्षा धर्मकामाः स्युः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथा तत्र वर्तेथाः तथा तत्र वर्तेथाः अथाभ्या आख्यातेषु अथाभ्या आख्यातेषु अथाभ्या आख्यातेषु ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणाः सम्मर्षिणः ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः युक्ता आयुक्ताः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः अलोक्षा धर्मकामाः स्युः अलोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् यथा ते तेषु वर्तेरन् यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः तथा तेषु वर्तेथाः तथा तेषु वर्तेथाः एष आदेशः एष आदेशः एष आदेशः एष उपदेशः एष उपदेशः एष उपदेशः एषा वेदोपनिषत् एषा वेदोपनिषत् एषा वेदोपनिषत् एतदनुशासनम् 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 एवमुपासितव्यम् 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 एवमुचैतदुपास्यम् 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 शन्नो मित्रः शं वरुणः शन्नो मित्रः शं वरुणः शन्नो मित्रः शं वरुणः शन्नो भवद्वर्यमा शन्नो भवद्वर्यमा शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्न इन्द्रो बृहस्पतिः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो विष्णुरुक्रमः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमो ब्रह्मणे नमो ब्रह्मणे नमस्ते वायो नमस्ते वायो नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मासि
प्रत्यक्षं ब्रह्मावादिशम् त्वामेव प्रत्यक्षं ब्रह्मावादिशम् त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् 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 सत्यमवादिशम् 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 तन्मामावीत् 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 तद्भक्तारमावीत् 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 आवीन्माम् आवीर्माम् आवीर्माम् आवीद्भक्तारम् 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 ॐ शान्तिः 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 ॐ